संजोरविसरवन्तु नः असमे रुद्रामे हणा पर्वता सुव्रत्रहत्ये भरहूतौ सजोखाः जाहा शग्गो सते स्तुवते धाये पजरा इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः अतुलितबलधामं हेमशैलावदेहम् दनुजवनकृशानां ज्ञानिनाम् अगरगण्यम् सकलगुणनिधानं वानराणामधीशम् रघुपतिप्रियभक्तं वातजातं नमामि। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे ध्यायामि ध्यानान्तरे आवाहनान्तरे चन्दनं समर्पयामि। श्रीखण्डं चन्दनं दिव्यं गण्डाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम्। चन्दनं समर्पयामि चन्दनान्तरेण अक्षदान् समर्पयामि। अक्षदाश्च सुरश्रेष्ठ कुङ्कुमाक्ता सुशोभितः मया निवेदिता भक्त्या गृहाण परमेश्वर। अक्षदान् समर्पयामि। हरिद्रां कुङ्कुमसौभाग्यद्रव्याणि समर्पयामि। कुलायिनी घृतवती पुरन्देहि स्योनिषेदसदने पृथिव्याः अभितवा रुद्राभ्यसवो गृह्णन्त्विमा ब्रह्मपीपिः सौ भगायाश्विनाथभृजो सादयतामि हत्वा। हरिद्रां कुङ्कुमसौभाग्यद्रव्याणि समर्पयामि। ऋतुकालोद्भवपुष्पाणि समर्पयामि। सुमाल्याधीनि सुगन्धीनि मालत्यादीनि वै प्रभो मयार्काणि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। पुष्पं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। नैवेद्यं निवेदयामि।